याते हेतर्मीढुट्टमहस्ते बभूवते धनुः। याते हेतर्मीढुष्टमहस्ते बभूवते धनुः। याते हेतर्मीढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। परिणो रुद्रस्य हेतर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः। परिणो रुद्रस्य हेतर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः। परिणो रुद्रस्य हेतर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः। अवस्थिरा मघवद्भ्यस्तनुष्वमीध्वस्तोकायतनयाय मृडया। अवस्थिरा मघवद्भ्यस्तनुष्वमीध्वस्तोकायतनयाय मृडया। अवस्थिरा मघवद्भ्यस्तनुष्वमीध्वस्तोकायतनयाय मृडया। ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः। ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः। ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः। तेषागुं सहस्रयो जने वधन्वानि तन्मसी। तेषागुं सहस्रयो जने वधन्वानि तन्मसी। सद्यो जातं प्रपद्यामि। सद्यो जातं प्रपद्यामि। सद्यो जातं प्रपद्यामि। सद्यो जाताय वै नमो नमः। सद्यो जाताय वै नमो नमः। सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व माम्। भवे भवे नाति भवे भवस्व माम्। भवे भवे नाति भवे भवस्व माम्। भवोद्भवाय नमः। भवोद्भवाय नमः। भवोद्भवाय नमः। वामदेवाय नमो ओ। वामदेवाय नमो ओ। वामदेवाय नमो ओ। ज्येष्ठाय नमः श्रेष्ठाय नमो। ज्येष्ठाय नमः श्रेष्ठाय नमो। ज्येष्ठाय नमः श्रेष्ठाय नमो। रुद्राय नमः कालाय नमः। रुद्राय नमः कालाय नमः। रुद्राय नमः कालाय नमः। कलविकर्णाय नमो बलविकर्णाय नमो। कलविकर्णाय नमो बलविकर्णाय नमो। कलविकरणाय नमो बलविकरणाय नमो। बलाय नमो बलप्रमथनाय नमः। बलाय नमो बलप्रमथनाय नमः। बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरे एभ्योऽथ घोरे एभ्यो। अघोरे एभ्योऽथ घोरे एभ्यो। अघोरे एभ्योऽथ घोरे एभ्यो। घोर घोरतरेभ्यः। घोर घोरतरेभ्यः। घोर घोरतरेभ्यः।
सर्वे एभ्यः सर्व शर्वे एभ्यो सर्वे एभ्यः सर्व शर्वे एभ्यो सर्वे एभ्यः सर्व शर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शिवो मे अस्तु सदा शिवो शिवो मे अस्तु सदा शिवो नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यः नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यः नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यः नमो गणेभ्यो गणपतिभ्यश्च भो नमः नमो गणेभ्यो गणपतिभ्यश्च भो नमः नमो गणेभ्यो गणपतिभ्यश्च भो नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः विध्यन्दनः कपर्दिनो विशल्यो बाणवागम् उत विध्यन्दनः कपर्दिनो विशल्यो बाणवागम् उत विध्यन्दनः कपर्दिनो विशल्यो बाणवागम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः अनेशन्नस्येषव आभुरस्य निषङ्गतिः अनेशन्नस्येषव आभुरस्य निषङ्गतिः हिरण्यगर्भः समवर्तताग्रे हिरण्यगर्भः समवर्तताग्रे हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् भूतस्य जातः पतिरेक आसीत् भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीन्द्यामुते माम् सदाधार पृथिवीन्द्यामुते माम् सदाधार पृथिवीन्द्यामुते माम् कस्मै देवाय हविषा विधेम कस्मै देवाय हविषा विधेम कस्मै देवाय हविषा विधेम मीढुष्टमशिवतमः शिवो नः सुमना भव मीढुष्टमशिवतमः शिवो नः सुमना भव मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि
परमे वृक्ष आयुधं निधाय कृत्तिं वसा न आचरपि नाकं बिभ्रदागहि। ये भूतानामधिपतयो विशिखासः कवर्धिनः। ये भूतानामधिपतयो विशिखासः कपर्दिनः। ये भूतानामधिपतयो विशिखासः कपर्दिनः। तेषागुं सहस्रयो जने वधन्वानि तन्मसि। तेषागुं सहस्रयो जने वधन्वानि तन्मसि। ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान्। ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान्। ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान्। तेषागुं सहस्रयो जने वधन्वानि तन्मसि। तेषागुं सहस्रयो जने वधन्वानि तन्मसि। स शिरा जातवेदा। स शिरा जातवेदा। स शिरा जातवेदा। अक्षरं परमं पदम्। अक्षरं परमं पदम्। अक्षरं परमं पदम्। वेदानागं शिरसि माता। वेदानागं शिरसि माता। वेदानागं शिरसि माता। आयुष्मन्तं करोतु माम्। आयुष्मन्तं करोतु माम्। आयुष्मन्तं करोतु माम्। मानो महान्तमुदमानो अर्भगं माध। मानो महान्तमुतमानो अर्भकं मान। मानो महान्तमुतमानो अर्भकं मान। उक्षन्तमुदमान उक्षितम्। उक्षन्तमुतमान उक्षितम्। उक्षन्तमुतमान उक्षितम्। मानो वधीः पितरं मोत मातरम्। मानो वधीः पितरं मोत मातरम्। मानो वधीः पितरं मोत मातरम्। प्रियामानस्तनुवो रुद्ररीरिषः। प्रियामानस्तनुवो रुद्ररीरिषः। प्रियामानस्तनुवो रुद्ररीरिषः। एष ते रुद्रभागस्तञ्जुषस्व। एष ते रुद्रभागस्तञ्जुषस्व। एष ते रुद्रभागस्तञ्जुषस्व। तेनावसेन परो। तेनावसेन परो। तेनावसेन परो। मूजवतो तीह्यवत धन्वा। मूजवतो तीह्यवत धन्वा। मूजवतो तीह्यवत धन्वा। पिनाकहस्तः कृत्तिवासाः। पिनाकहस्तः कृत्तिवासाः। पिनाकहस्तः कृत्तिवासाः। सगं सृष्टजित् सोमपा। सगं सृष्टजित् सोमपा। सगं सृष्टजित् सोमपा। बाहुषद्यो ऊर्ध्वधन्वा। बाहुषद्यो ऊर्ध्वधन्वा। बाहुषद्यो ऊर्ध्वधन्वा। प्रतिहिताभिरस्ता। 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 बृहस्पते परिदीया। बृहस्पते परिदीया। बृहस्पते परिदीया। रथेन रक्षोह मित्रागुम् अपबाधमानः। रथेन रक्षोह मित्रागम् अपबाधमानः। रथेन रक्षोह मित्रागम् अपबाधमानः।
विश्वं भूतं भुवनं चित्रं विश्वं भूतं भुवनं चित्रं विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् बहुधा जातं जायमानं च यत् बहुधा जातं जायमानं च यत् सर्वोऽह्येष रुद्रस्तस्मै सर्वोऽह्येष रुद्रस्तस्मै सर्वोऽह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु रुद्राय नमो अस्तु रुद्राय नमो अस्तु ये पथां पथि रक्षय ऐलभृदाय व्युधः ये पथां पथि रक्षय ऐलभृदाय व्युधः ये पथां पथि रक्षय ऐलभृदाय व्युधः तेषागुं सहस्रयोजने वधन्वानि तन्मसि तेषागुं सहस्रयोजने वधन्वानि तन्मसि अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीगश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः अहीगश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः अहीगश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः नमो भिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहं देभ्यो करं नमः अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्याम् प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्याम् प्रमुञ्च धन्वनस्त्वमुभयोरार्थ्नियोर्ज्याम् याश्च ते हस्त इषवः पराता भगवो वप याश्च ते हस्त इषवः पराता भगवो वप याश्च ते हस्त इषवः पराता भगवो वप य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि तेषागं सहस्रयोजने वधन्वानि तन्मसि